नस्य महिमातो जायांच परखः पादो सत्स्वाभूतानि त्रिपादस्यामृतान्नमे त्रिपादो धौदयपुरुखः पादस्येह भवत पुनः ततो विखुं व्यग्रामतिशासन न शरणयहे ततो विराजयत विराज अधिपुरुखः सजातु अत्यरिच्यता पश्चात् भूमिमधोपरः तस्मा जज्ञाय सर्वभूताः अमृतं प्रेखदाशम पशुस्पर्शके भायव्या नारेण ग्राम्य तस्मा जज्ञाय सर्वभूतानि च सामानि जतिरे तस्मादजाय तस्मादसवा अजायन्त झेके गावो हजतिरे तस्मा जाता अजावयः तं जज्ञाम्बरहिक प्रोक्षन् पुरुषं जातमग्रतः तेन देव अजयन् साध्यानिकायस्य जनपरखां व्याजधो कपिलाभ्यकल्पयन् मुखं किमस्यासेत् माह केवलोपाद उच्यते ब्रह्मणो समुखमा षड्बाहो राजन्नः कृतः उरु तदस्य जर्मैः परिव्याद्वैसोद्रो अजायता चन्द्रमा मनसो जातच्च सूर्यो हेलो हेलो वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव। सर्वे देवाः यत् स्थाने सर्वदा स्वर्गम्यो
स्वर्ग बोलନ୍ତୁ कदाचित् गाहन्ति तत विपिन सङ्गीत कवर मुदाभिरी नारी बदन कमला स्वाद मधुकम् रमा शम्भु ब्रह्मा नरपति महेशा चितपदो जगन्नाथ स्वामी नयन पथगामी द्रुकुलं नेत्रान्ते सहचर कटाक्षं विदधते सदा श्रीमत वृन्दा वनवसति लीला परिचय जगन्नाथ स्वामी नयन पथगामी भवतु मे महाम्भूते स्थिरे कनक रुचिरे नील शिखरे वसन्त्रासाद्यान्तं सहज बलभद्रेण बलिनाम् सुभद्रां मध्यस्थं सकल सुरसेवां वसरदो जगन्नाथ स्वामी नयन पथगामी भवतु मे रथारूढ़ गच्छन् पथि मिलित देवपतये स्तुति प्रादुर्भाव प्रतिपदमुपाकर्ण्य सदयम् दया सिन्धुर्बन्धु सकल जगतां सिन्धु सुतया जगन्नाथ स्वामी नयन पथगामी भवतु मे। कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासग्रे वरमौक्तिकं करतले वेणुं करे कङ्कणम्
सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणि अथ सहस्रनाम ॐ क्लीं देवः कामदेवः कामबीजशिरोमणिः श्रीगोपालो महीपालः सर्ववेदाङ्गपारगः धरणीपालको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसुः मत्स्यो भीमः कुहुभर्ता हर्ता वाराहमूर्तिमान् नारायण हृषीकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः शर्वरिप्रियकारकः कमलामुखलोलाख्यः पुण्डरीकशुभावहः दुर्वासाः कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपतिर्गोत्रः कालिन्दी प्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः नन्दादि गोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधिः कळङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलाम्बरो देवो हरिदुर्दममर्दनः सहस्राक्षपुरीभेत्ता महामारी विनाशनः शिवः शिवतमो भेत्ता बलारातिप्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारधीः श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रतिराजः वृन्दापतिः कुलग्रामी धामी ब्रह्मसनातनः रेवतीरमणो रामश्चञ्चलश्चारुलोचनः रामायणशरीरोऽयं रामो रामः श्रियः पतिः शर्वरः शर्वरी शर्वः सर्वत्र शुभदायकः राधा राधयितो राधी राधाचित्तप्रमोदकः राधारति सुखोपेतो राधा मोहनतत्परः राधावशीकरो राधा हृदयाम्भोजषट्पदः राधालिङ्गनसम्मोहो राधानर्तनकौतुकः राधासञ्जातसम्प्रीति राधाकामफलप्रदः वृन्दापतिः कोशनिधिः कोकशोकविनाशकः चन्द्रापतिश्चन्द्रपतिश्चण्डकोदण्डभञ्जनः रामो दाशरथी रामो भृगुवंशसमुद्भवः आत्मा रामोजितक्रोधो मोहो मोहान्धभञ्जनः वृषभानुर्भवो भावः काश्यपिः करुणानिधिः कोलाहलो हळिहाळि हेळि हळधरप्रियः राधामुखाब्जमार्तण्डो भास्करो रविजो विदुः विधिर्विधाता वरुणो वारुणो वारुणिप्रियः रोहिणी हृदयानन्दी वसुदेवात्मजो बली नीलाम्बरो रोहिणेयो जरासन्धवधूमलः नागो नवाम्भो विरुदो विरहावरदो बली गोपतो विजयी विद्वान् श्रीविष्टः सनातनः परशुरामवचग्राही वरग्राही शृगालः दमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नी यशस्त्राता जरव्याधिविघातकः द्वारकावासतत्त्वज्ञो हुतासनवरप्रदः यमुनावेगसंहारी नीलाम्बरधरः प्रभुः विभुः शरासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्ष्मणो लक्ष्यो रक्ष्यो वंशविनाशनः वामनो वामनीभूतो अवामनो वामनारुहः यशोदानन्दनः कर्ता यमलार्जुनमुक्तिदः उलुखली महामानी दामबद्धा ह्वैषमी भक्तानुकारी भगवान् केशवो चलधारकः केशिहा मधुहा मोहि वृषासुरविघातकः अघासुरविनाशी च पूतना मोक्षदायकः कुब्जा विनोदि भगवान् कंसमृत्युर्महामकी
अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कन्दर्पकोटिलावण्यश्चन्द्रकोटिसुशीतलः रविकोटिप्रतीकाशो वायुकोटिमहाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः कमले कमलाख्यश्च कमलामुखलोलुपः कमलाव्रतधारी च कमलाभः पुरन्दरः सौभाग्याधिकचित्तोऽयं महामायी महोत्कटः तारकारिः सुरत्राता मारे च क्षोभकारकः विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः लङ्काधीपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो वीरो वारिधिबन्धनः खरदूषणसंहारी साकेतपुरवासनः चन्द्रावलीपतिः कुलः केशिकंसवधूमरः माधवी मधुहा माध्वी माध्विको माधवो मधुः मुञ्जाटविगाहमानो धेनुकारिर्धरात्मजः वंशीवटविहारी च गोवर्धनवनाश्रयः तथा ताळवनोद्देशी भण्डीरवनशकः तृणावर्तकथाकारी वृषभानुसुतापतिः राधाप्राणसमो राधा बदनाब्जमधुव्रतः गोपरञ्जनदैवज्ञो लीलाकमलपूजितः क्रीडाकमलसन्दोहो गोपिकाप्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गी रङ्गमहीरुहः कामः कामारिभक्तोऽयं पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः अम्बुजो ब्रह्मसाक्षी च योगी दत्तवरो मुनिः ऋषभः पर्वतो ग्रामो नदी पवनवल्लभः पद्मनाभः सुरज्येष्ठो ब्रह्मा रुद्रो हि भूषितः गणानां त्राणकर्ता च गणेशो ग्रहिणोग्रही गणाश्रयो गणाध्यक्षः क्रोडीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मथुरावल्लभो धूरी भ्रमरः कुन्तली कुन्तिसुतरक्षी महामखी यमुना वरदाता च कश्यपस्य वरप्रदः शङ्खचूडवधोद्दामो गोपीरक्षणतत्परः पाञ्चजन्यकरो रामे त्रिरामी वनजोजयः फाल्गुनः फाल्गुनसखो विराधवधकारकः रुक्मिणीप्राणनाथश्च सत्यभामाप्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अङ्कुशो भूसुरो भामो भामको भ्रामको हरिः सरलः शाश्वतो वीरो यदुवंशे शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः महाधनो महावीरो वनमाला विभूषणः तुलसीदामशोभाढ्यो जालन्धरविनाशनः शूरः सूर्यमृकण्डश्च भास्करो विश्वपूजितः रविस्तमोहावन्निश्च बाडवो वडवानलः दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो बृन्दानाथोऽवरोधकः प्रपञ्ची पञ्चरूपश्च लतागुल्मश्च गोपतीः गङ्गा च यमुना रूपो गोदावेत्रवती तथा कावेरी नर्मदा तापी गण्डके सरजुस्तथा राजसस्तामसः सत्त्वी सर्वाङ्गी सर्वलोचनः सुधामयो अमृतमयो योगिनी वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णुः शचीपतिः वंशी वंशधरो लोको विलोको मोहनाशनः रवो रावो बालो बालवलाहकः शिवो रुद्रो नलो नीलो लाङ्गली लाङ्गलाश्रयः पारदः पावनो हंसो हंसारूढो जगत्पतिः मोहिनी मोहनो मायी महामायो महामखी वृषो वृषा कपिः कालः कालिदमनकारकः कुब्जा भाग्यप्रदो वीरो रदकक्षयकारकः कोमलो वारुणो राजा जलजो जलधारकः हारकः सर्वपापघ्नः परमेष्ठी पितामहः खड्गधारी कृपाकारी राधारमणसुन्दरः द्वादशारण्यसम्भोगी शेषनागफणालयः कामः श्यामः सुखः श्रीदः श्रीपतिः श्रीनिधिकृतिः हरिर्हरो नरो नारो नरोत्तम इषुप्रियः गोपाली चित्तहर्ता च कर्ता संसारतारकः आदिदेवो महादेवो गौरी गुरुरनाश्रयः साधुर्मधुर्विधुर्धाता त्राता क्रूरपरायणः रोलम्बी च हयग्रीवो वानरिर्वनाश्रयः
वनं वने वनाध्यक्षो महावन्द्यो महामुनिः स्यमन्तकमणिप्राज्ञो विज्ञो विघ्नविघातकः गोवर्धनो वर्धनीयो वर्धनो वर्धनप्रियः वर्धन्यो वर्धनो वर्धिष्णुः सुमुखप्रियः वर्धितो वृद्धको वृद्धो वृन्दारकजनप्रियः गोपालरमणे भर्ता साम्बकुष्ठविनाशकः रुक्मिणीहरणः प्रेम प्रेमि चन्द्रावलिपतिः श्रीकर्ता विश्वभर्ता च नरो नारायणो बलि गणो गणपतिश्चैव दत्तात्रेयो महामुनिः श्वः श्रेयसं शिवं भद्रं भावुकं भाविकं शुभं शुभात्मकः शुभस्यास्ता प्रशास्ता मेघनादः ब्रह्मण्यदेवो दीनानाम् उद्धारकरणक्षमः कृष्णः कमलपत्राक्षः कृष्णकमललोचनः कृष्णः कामी सदा कृष्णः समस्तप्रियकारकः नन्दो नन्दी महानन्दी मादी मादनकः किळि मिळि हीळि गिळि गोळि गोळो गोळालयो गुळि गुग्गुळि मारकी शाखी बटः पिप्पळकः कृति म्लेच्छः कालकर्ता च यशोदा यश एव च अच्युतः केशवो विष्णुर्हरिः सत्यो जनार्दनः हंसो नारायणो लोलो नीलो भक्तिपरायणः जानकी वल्लभो रामो विरामो विघ्ननाशनः सहस्रांशुर्महाभानुर्वीरबाहुर्महोदधिः समुद्रोऽभिरकु